मह्यं प्रदत्तः विषयः व्युत्पत्तिवादस्य सामान्यतः परिचयः, तादृशग्रन्थाध्ययनस्य अध्यापनस्य च प्रयोजनं, तथा च शास्त्रप्रपञ्चे अस्मिन् सारस्वतप्रपञ्चे व्युत्पत्तिवादस्य कः स्तरः इति, तथा च अवश्यं ज्ञेयाः विषयाः के व्युत्पत्तिवादे इति यथामति यथाशक्ति यथा कालञ्च अहं प्रतिपादयिष्यामि। तत्र आदौ नाम ग्रन्थस्य वर्तते व्युत्पत्तिवादः इति। व्युत्पत्तिवादः इत्यत्र व्युत्पत्तिशब्दस्य अनेके अर्थाः वर्तन्ते। तत्र तावत् व्युत्पत्तिः वदति इति व्युत्पत्तिवादः इति अस्य अर्थः। कर्मणि अण् इत्यनेन अत्र अस्य निष्पत्तिः भवति। व्युत्पत्तिः नाम सामान्यतः शक्तिः इत्यर्थः वर्तते। अस्मिन् ग्रन्थे शक्तिनिरूपणमपि कृतमस्ति। प्रकृतीनां यथा सन्दर्भे शक्तिः निरूपिता, मुख्यतया च प्रत्ययानां, सुप्रत्ययानां तथा च अख्यातप्रत्ययानां च शक्तिः कुत्र वर्तते इति सुस्पष्टं निरूपितं वर्तते। तथा च यत्र च शक्तेः बाधः भवति, मुख्यार्थबाधे सति लक्षणा कुत्र, साम्प्रतिकी लक्षणा कुत्र स्वीकर्तव्या, निरूढलक्षणा कुत्र स्वीकर्तव्या इत्यपि च साधु निरूपितं वर्तते। तादृशशक्तिनिरूपणं शक्तेः ग्रहः, तादृशशक्तिग्रहस्य शाब्दबोधं प्रति कार्यकारणभावः, आकाङ्क्षा, आकाङ्क्षाया ज्ञानस्य तथा च शाब्दबोधस्य च कार्यकारणभावः। व्युत्पत्तिः नाम कार्यकारणभावः इत्येव प्रसिद्धिः वर्तते। न्यायकोशेष्वपि व्युत्पत्तिः नाम कार्यकारणभावः इत्येव उक्तमस्ति। तयोः अत्र कार्यकारणभावः इत्युक्तौ आकाङ्क्षा ज्ञानस्य तथा च शाब्दबोधस्य कार्यकारणभावः अत्र मुख्यतया निरूप्यते। यतोहि प्रसिद्धः यः आकाङ्क्षाग्रहः तस्य अत्र कारणत्वं यत्र वक्तुं न शक्यते, यत्र बाधितं भवति तत्र तत्र आकाङ्क्षावैचित्र्येण शाब्दबोधः निरूप्यते। तत्र आदौ किञ्चित् उपोद्घाततया अहं ग्रन्थस्य ग्रन्थकारस्य च किञ्चित् परिचयं वदामि। अत्र न्यायशास्त्रे परम्पराद्वयी वर्तते, प्राचीनपरम्परा तथा च नव्यपरम्परा इति। तत्र तावत् प्राचीनपरम्परायां न्यायसूत्रं, न्यायभाष्यं, वार्तिकं तथा च तात्पर्यटीका, परिशुद्धिः इति पञ्चपुटी इति प्रसिद्धिः अस्ति। एतत् अनुरोधेनैव एतदुपरि एव अनेके ग्रन्थाः आगताः, प्राचीनग्रन्थाः उदयनाचार्यपर्यन्तम्। कुसुमाञ्जलि, कन्दलि, किरणावली इत्यादि प्रसिद्धाः ये ग्रन्थाः, एते ग्रन्थाः प्रमेये एव एतेषां परिश्रमः वर्तते। प्रमेयसौष्ठवार्थमेव एते ग्रन्थाः रचिताः। परन्तु प्रमाणविचारे अपि बद्धश्रद्धाः सन्तः प्रमाणे विशेषतः विचारः कर्तव्यः, लक्षणं कर्तव्यं, परिष्कारेण तस्य बन्धनं कर्तव्यम् इति विवक्षया तत्र नव्यशास्त्रं, नवीनन्यायशास्त्रस्य केचन ग्रन्थाः रचिताः। तत्र मूर्धन्यः अस्ति अस्माकं तत्त्वचिन्तामणिकारः गङ्गेशोपाध्यायः इति। प्राचीनग्रन्थेषु बहु विस्तृततया वर्णनं वर्तते, विस्तारेण वर्णनम् अस्ति चेदपि तत्र शब्देषु बहु काठिन्यमस्ति। नवीनग्रन्थेषु विस्तारः अधिकः न भवति, अति लघुशब्देन तत्र उपवर्णनं भवति। तथा च निदितिकारस्य गङ्गेशोपाध्यायकृत तत्त्वचिन्तामणेः अनेकानि व्याख्यानानि तत्र दृश्यन्ते। प्रायः तत्र एतेषु दिवसेषु मम मित्रेण तस्य पट्टिकापि रचिता। 400 व्याख्यानानि वर्तन्ते।
104 व्याख्यानानि अस्य व्याख्यान उपव्याख्यान परंपरा चिन्तामणेः वर्तते। तत्र प्रायः उपलभ्यमानाः एते ग्रन्थाः। तत्र लुप्ताः अनेके ग्रन्थाः वर्तन्ते। तादृश चिन्तामणेः माहात्म्यम् इदमस्ति। व्यासतीर्थ श्रीमच्चरणानां चरित्रेपि वयं व्यासयोगिचरितेपि इदं वयं पश्यामः। चिन्तामणि ग्रन्थस्य यः व्याख्यानं करोति सैव पंडितः इति तथा प्रतीतिः आसीत् तस्मिन् काले। सैव महामहोपाध्यायः भवति इति। तदर्थमेव तादृश महामहोपाध्याय उपाधि लोलुपतया एव अनेके ग्रन्थाः अनेकानि व्याख्यानानि रचितानि। तत्र प्रसिद्ध अद्वैत ग्रन्थेषु अद्वैत वेदान्ते वेदान्त परिभाषा इति ग्रन्थः दृश्यते। तत् ग्रन्थकर्तरापि स्वमाहात्म्य कथनावसरे उक्तं मया चिन्तामणेः व्याख्यानं कृतमस्ति। तच्च व्याख्यानम् ईदृशमस्ति यत् 10 व्याख्यानानां खण्डनात्मकमस्ति इति स्वमाहात्म्यं तत्र कथितमस्ति। तादृशः अयं ग्रन्थः तत्त्वचिन्तामणि इति ग्रन्थः। तस्य जयदेवमिश्रेण इत्येवं रीत्या अनेकैः तत्र व्याख्यानानि रचितानि। वर्धमानः, जीवनाथः, गंगादित्यः, घटेशोपाध्यायः इत्यादयः अनेके तत्र ग्रन्थकाराः वर्तन्ते प्रसिद्धाः। तत्र प्रधानतया दीधिति ग्रन्थः, रघुनाथशिरोमणिना रचितः दीधिति ग्रन्थः इदानीं बहु पठनपाठन परम्परायां वर्तते। यस्य ग्रन्थस्य गाम्भीर्यमस्ति, यस्य ग्रन्थस्य विचारेण छात्राणां विदुषां च उपकारः अस्ति, तादृशग्रन्थः एव प्रवाहे तिष्ठति। अस्माभिः इदम् अवलोकितम्। अस्मिन् सन्दर्भेपि अनेके ग्रन्थाः रचिताः अनेकैः विद्वद्भिः, परन्तु सः ग्रन्थः तस्मिन् काले एव तत्र राराजते। परन्तु शतशतमानेषु राराजमानः ग्रन्थः इत्युक्तौ तस्य तथा माहात्म्यं तथा ग्रन्थे गभीरता अपेक्षते, विषयेषु गभीरता अपेक्षते। तादृशः अयं ग्रन्थः दीदिति ग्रन्थः। तस्य मथुरानाथेन जगदीशतर्कालङ्कारेण च व्याख्यानं कृतं, परन्तु जगदीशतर्कालङ्कारस्य मथुरानाथस्य च व्याख्यानम् अति संक्षिप्तं वर्तते। तदुत्तरं 16 शतमान अन्तिमकाले, 17 शतमान आरम्भकाले च गदाधरभट्टाचार्यैः तादृशदीदितिग्रन्थस्य विस्तृतव्याख्यानं कृतमस्ति। तस्य व्याख्यानस्य माहात्म्यं विद्वद्भिः अनुभूय एव तत्र तस्य आनन्दः अनुभोक्तव्यः। तादृशः अयं गादाधरी ग्रन्थः। दीदितिकारः अतिसंक्षिप्तवाची अस्ति। एकं स्वराक्षरमपि सः अधिकं न प्रयुङ्क्ते। यथा व्याकरणग्रन्थेषु पाणिनिसूत्रेषु श्रूयते अर्धमात्रा लाघवेनापि पुत्रोत्सवं मन्यन्ते इति, तथा दीदितिकारस्य विषये श्रूयते। सः एकं प्रतीकधारणेषु पक्षताग्रन्थे आरम्भे भट्टाचार्यः अयं गदाधरभट्टाचार्यः अमुं विषयं प्रकटयति। तत्र प्रत्यक्षाविति इति प्रतीकग्रहणावसरे दीदितिकारेण स्वराक्षरं न्यूनता कृता। तत्र तादृश स्वराक्षरेण तत्र प्रतीकं किं, तस्य मूलं कथम् अस्ति इति निर्णयः अस्माभिः कर्तुं शक्यते। तादृश अति संक्षिप्त वाक् अस्ति अयं दीदितिकारः इति। तत्र च तादृशदीदितेः चकारस्यापि कः अर्थः इति अति विस्तृततया व्याख्यानं भट्टाचार्यैः, गदाधरभट्टाचार्यैः स्वपाण्डित्या कृतमस्ति। तावदेव न, 6 भट्टाचार्यैः रचिताः सन्ति। तत्र 6 ग्रन्थेषु प्रामाण्यवादः, शक्तिवादः तथा च व्युत्पत्तिवादः इति वादत्रयमिति प्रसिद्धिः अस्ति। परन्तु प्रामाण्यवादः इति अयं यः ग्रन्थः, सः मणिदीदिति मणेः व्याख्याभूतदीदितेः एव व्याख्यानं। शक्तिवादः तथा च व्युत्पत्तिवादः स्वतन्त्रग्रन्थः। 6 ग्रन्थेषु अन्यतमः अयं ग्रन्थः व्युत्पत्तिवादः इति। तत्र इदमस्माभिः द्रष्टुम् एकं माहात्म्यं ज्ञातुं शक्यते। तादृश 16 शतमानः यः वर्तते, 16 शतमानः
तस्मिन् काले त्रयः नवीनाः समुत्पन्नाः। अतिदिग्गजाः तत्तशास्त्रे निपुणाः इति ये बहुश्रुताः सन्ति तादृशाः दिग्गजाः त्रयः। व्याकरणशास्त्रे नागेशभट्टः, मीमांसाशास्त्रे च खण्डदेवाचार्यः, न्याये च गदाधरभट्टः। एते त्रयः प्रायः समकालीनाः सन्ति। एते त्रयः प्रायः समकालीनाः नव्य दर्शने नव्य प्रपंचे एव अत्यंत क्रांतिकारिणः इति वक्तुं शक्यते अवश्यं। यतोहि व्याकरणेपि या प्राचीन परंपरा आसीत् तत्र मंजूषा भूषणसारादि ग्रन्थरचनेन नागेशभट्टेः महान् उपकारः कृतः। एवं मीमांसा ग्रन्थेपि खण्डदेवाचार्यैः भट्टदीपिका, भट्टकौस्तुभं तथा च भाट्टरहस्यमिति शाब्दबोध संबंधी शब्दार्थ निर्णयार्थमेव प्रवृत्तः अयं ग्रन्थः भाट्टरहस्यमिति ग्रन्थः। तथा च न्यायशास्त्रे मणेः शब्दखण्डः, विभक्त्यर्थ निर्णयः, तथा च गदाधरभट्टाचार्यस्य व्युत्पत्तिवादः, यस्य शाब्दबोधे अतीव रतिः अस्ति, अतीव रतिः यस्य वर्तते। तथा च शब्दतत्त्वं शब्दार्थतत्त्वं च यः जिज्ञासते तादृशेण विदुषा अवश्यम् एते त्रयः अपि ग्रन्थाः अध्येतव्याः। लघुमञ्जूषा, भट्टरहस्यं तथा च व्युत्पत्तिवादः। भट्टरहस्ये तावत् व्युत्पत्तिवादस्य तथा च लघुमञ्जूषायाः उभयोरपि खण्डनं दृश्यते। उभयोरपि खण्डनं कृत्वा खण्डदेवाचार्यैः स्वकीयः एव अत्र कश्चन विचारः अत्र प्रकटितः वर्तते। सर्वत्र क्लेशः तु सर्वत्र अस्ति। शाब्दबोध निर्णयार्थम् अनुगमः केनापि कर्तुं न शक्यते। उदाहरणार्थम् इदानीं नश्यति अथवा करोति अथवा गच्छति इत्यादि स्थलेषु, रामः ग्रामं गच्छति इत्यादि स्थलेषु नैयायिकमते तावत् प्रथमान्तमुख्यविशेषकः शाब्दबोधः। तत्र आख्यातार्थः कृतिः, आख्यातार्थस्य कृतौ शक्तिः अस्ति इति नैयायिकेन निर्णीतम्। परन्तु आख्यातार्थः कृतिः इति सर्वत्र वक्तुं न शक्यते। यथा घटो नश्यति इत्यादि स्थले नश्यति इत्यत्र तादृश नाशानुकूला कृतिः घटे बाधिता इति कृत्वा तत्र तावत् नाशप्रतियोगित्वम् इत्यादि रीत्या तत्र प्रतियोगित्वमिति अर्थः क्वचित् आख्यातस्य, क्वचित् च आश्रयत्वमिति अर्थः। यत्र सविषयकधातुयोगः जानाति इत्यादि धातुयोगः भवति, सविषयक ज्ञाधात्वादियोगः यत्र आख्यातस्य भवति तादृशस्थले आख्यातस्य आश्रयत्वमर्थः स्वीक्रियते। चैत्रः जानाति इत्युक्तौ चैत्रः ज्ञानाश्रयः, चैत्रः इच्छति इत्यत्र इच्छाश्रयः इत्यादि रीत्या। अतः सर्वत्र कृतो शक्तिः इति कृत्वा तादृश आख्यातजन्य कृत्युपस्थितिः तादृश शाब्दबोधं प्रति कारणं, नाम कृतिमुख्यविशेषक शाब्दबोधं प्रति कारणम् इति एकविधकार्यकारणभावः अनुगतः क्वापि वक्तुं न शक्यते। अतः सर्वत्र कार्यकारणभावः विद्यते, आकांक्षावैचित्र्यं कल्पनीयं। परन्तु त्रिषु ग्रन्थेषु नाम लघुमञ्जूषा, भट्टरहस्यं तथा च व्युत्पत्तिवादः, त्रिषु ग्रन्थेषु स्वैः स्वैः तथा यत्नः कृतः यथा लाघवं सम्पादयितुं शक्यते शास्त्रे तथा तैः यत्नः कृतः अस्ति। तत्र एतेषु ग्रन्थेषु राराजमानः अति विस्तृतः ग्रन्थः इत्युक्तौ व्युत्पत्तिवादग्रन्थः वर्तते। तत्र च अयं व्युत्पत्तिवादग्रन्थः सर्वेषाम् उपकारकः अस्ति, केवलं नैयायिकानां न, वैयाकरणानां मीमांसकानां सर्वेषामपि उपकारकः अयं ग्रन्थः अस्ति। तत्र व्युत्पत्तिवादस्य अनेकानि व्याख्यानानि वर्तन्ते, प्रसिद्धव्याख्यानानि वर्तन्ते। जया नामक व्याख्यानमस्ति, तत्र महामहोपाध्याय धर्मदत्त झा महोदय झा व्याख्यानमित्येव प्रसिद्धमस्ति। जयदेव मिश्रेण रचिता जया व्याख्यानमस्ति। गूढार्थतत्त्वालोकः महामहोपाध्याय धर्मदत्त झा व्याख्यानमिति। गूढार्थतत्त्वालोकस्य तु माहात्म्यं तथा अस्ति, व्युत्पत्तिवादस्य क्रोडपत्रमित्येव उच्यते। यद्यपि आन्तं तैः न रचितं तथापि यावदुपलभ्यते तत् क्रोडपत्रात्मकम् अत्यन्त परिष्कारेण सुबन्धितः अयं ग्रन्थः अस्ति गूढार्थतत्त्वालोकः इति। तथा च प्रकाश इति व्याख्या वर्तते।
खुद्दीजा इति महोदयेन विरचितं शास्त्रार्थ कलानामिका वेणीमाधव शुक्ल महोदयैः रचितं तथा च दीपिका इति शिवदत्तमिश्रस्य व्याख्यानमस्ति इति प्राचीनव्याख्यानानि एतानि वर्तन्ते इतोपि वर्तन्ते प्रसिद्धानि एतान्येव तत्र अर्वाचीनम् इत्युक्तौ आदर्शव्याख्या इति सुदर्शनाचार्यैः रचितः ग्रन्थः एवं एतेषु कालेषु रामानुजताताचार्यैः अपि व्युत्पत्तिवादस्य विद्वन्मनोरमा इति व्याख्यानं कृतमस्ति तादृश अनेक व्याख्यान मण्डितः अयं ग्रन्थः व्युत्पत्तिवादग्रन्थः तादृश व्युत्पत्तिवादस्य अध्ययनं यदि कर्तव्यं चेत् तर्हि अवश्यं तेन आदौ किञ्चित् व्याकरणज्ञानम् अपेक्षते तत्रापि विशेषतः कारकप्रकरणस्य सर्वांशज्ञानम् अपेक्षते न्यूनातिन्यूनं समग्रकारकप्रकरणं यस्य बुद्धिस्तं सैव व्युत्पत्तिवादं सम्यक् अवगन्तुं प्रभवति यतो हि भट्टाचार्यैः तथा यत्नः कृतः अस्ति अनुशासनसिद्ध अर्थः एव वाच्यार्थः यथा भवेत् तथा यत्नः कृतः अस्ति क्वचिदेव यत्र युक्तिविरोधः वर्तते तादृशयुक्तिविरोधे सत्येव स्वीयः सूत्रार्थः वर्णितः प्राचीन वैयाकरणानां सूत्रार्थशैलीं परित्यज्य स्वीय सूत्रार्थवर्णनमपि तत्र तत्र चतुर्थीकारकादिषु भट्टाचार्यैः कृतमस्ति अतः अवश्यं तत्र व्याकरणज्ञानं तु अवश्यम् अपेक्षते तादृश गदाधरभट्टाचार्यः तस्य महिमा तु सर्वैः ज्ञायते एव तथा च एवमपि श्रूयते अन्ते तैः वैष्णवदीक्षापि स्वीकृता ते तु वङ्गदेशीयाः बङ्गालदेशीयाः तैः चैतन्यमहाप्रभूनां सहवासेन तेषां शिष्यत्वम् ऊढ्वा तैः वैष्णवदीक्षापि अन्त्यकाले स्वीकृता इत्यपि श्रूयते तथा च तद् अनुभूयते अस्माभिः व्युत्पत्तिवादे यद्यद् उदाहरणं स्वीकरोति तत् सर्वमपि प्रायः विष्णु सम्बन्धि उदाहरणान्येव तत्र तत्र स्वीकरोति इति भट्टाचार्यः तादृशः गदाधरभट्टाचार्यः तैः कदा एते ग्रन्थाः कथं रचिताः इति अस्माभिः ऊहितुमपि न शक्यते एतावन्तमपि कालं पण्डिताः तत् सामग्रेण सामस्तेन ज्ञातुम् अशक्ताः सन्ति तादृश व्युत्पत्तिवादस्य आदौ तत्र तैः उक्तं तत्र के नियमाः अवश्यं ज्ञातव्याः इति उक्तं तत्र अनेके नियमाः तत्र तत्र प्रसक्ताः यथा यथा सम्भवं तैः कल्पिताः नियमाः सन्ति सामान्यतः आदौ एव प्रथमपङ्क्तौ एव उक्तं तैः शाब्दबोधे एकपदार्थे अपरपदार्थस्य संसर्गः संसर्गमर्यादया भासते इति तैः प्रथमपङ्क्तिः रचिता वर्तते तत्र तावत् आकाङ्क्षा द्विविधा भवति एका सौभिव्याहाररूप आकाङ्क्षा तथा च अनुपूर्वीरूप आकाङ्क्षा इति उच्यते इदानीम् उदाहरणार्थं सौभिव्याहाररूप आकाङ्क्षा इत्युक्तौ नीलो घटः इत्यत्र नीलपद घटपदयोः सौभिव्याहारः नाम सामानाधिकरण्यं नाम तच्च एकवाक्यघटकतया सामानाधिकरण्यम् एकवाक्यघटकतया सामानाधिकरण्यमेव सौभिव्याहारः इति उच्यते तादृश नीलो घटः इति यद्वाक्यम् अस्मिन् वाक्ये नीलपदघटपदयोः सौभिव्याहारः अस्ति एतादृश सौभिव्याहाररूप आकाङ्क्षा एका अपरा च घटम् इत्यादि स्थलेषु नैयायिकमते तु शक्तं पदं तस्मात् शक्तं पदम् इति यस्मात् उच्यते तस्मात् घटपदस्य घटपदार्थे शक्तिः अम्पदस्य अर्थात् अम्प्रत्ययस्य च कर्मत्वे शक्तिः यस्मात् तस्मात् अत्र शक्तपदद्वयमस्ति अतः घटम् इति पदं नास्ति सुप्तिगन्तं पदं नास्ति न्यायमते तु अतः घटम् इति तस्य मते वाक्यं भविष्यति तत्र घटपदस्य तथा च अम्पदस्य च या आकाङ्क्षा अस्ति सा आकाङ्क्षा अनुपूर्वीरूप आकाङ्क्षा इत्युच्यते सा च घटपदाव्यवहितोत्तरत्वम् अम्पदे विद्यमानम् अम्पद अव्यवहितपूर्ववृत्तित्वं घटपदे विद्यमानमिति उभयविधमपि वक्तुं शक्यते अतः तादृश अव्यवहितत्वघटित अव्यवहितकालघटितः अनुपूर्वी एव आकाङ्क्षा अनुपूर्वीरूप आकाङ्क्षा इति उच्यते तत्र
सम्बन्धः यः अस्ति सम्बन्धः द्वेधा भासते। वृत्तिभास्य सम्बन्धः आकाङ्क्षाभास्य सम्बन्धः इति उच्यते। वृत्तिभास्यः सम्बन्धः इत्युक्तौ घटपदस्य कुत्र शक्तिः इत्युक्तौ अन्य अन्य दार्शनिकैः अन्यत्र अन्यत्र शक्तिः उक्ता अस्ति। जातौ शक्तिः इति मीमांसकैः उक्तम् आकृत्यधिकरणन्यायेन विशेष्यं नाभिधागच्छेत् क्षीणशक्तिर्विशेषणे इत्यादि तन्त्रवार्तिकरीत्या वार्तिकोक्तरीत्या। अतः घटपदस्य घटत्वे एव शक्तिः। तर्हि घटम् आनय इत्यादौ आनयनरूपकर्मत्वम् आनयनरूपक्रिया घटत्वे बाधिता इति यदा बाधप्रतिसन्धानं भवति तादृश अन्वयानुपपत्तिरूप बाधप्रतिसन्धानोत्तरं घटपदस्य घटत्वे शक्तिरस्ति चेदपि घटे तत्र लक्षणा स्वीक्रियते। घटः तत्र आक्षेपात् लभ्यते, शाब्दत्वसम्पादनार्थं घटे तत्र लक्षणा स्वीक्रियते इति जातौ शक्तिः सर्वत्र व्यक्तौ लक्षणा इति उपपादितम्। इतोपि यदि विशेषतः चिन्तनीयं चेत् यत्र कर्मत्वम् अर्थात् द्वितीया प्रयोगः तत्रैव व्यक्तौ लक्षणा स्वीक्रियते। करणादिप्रयोगस्तरे तु जातेः अपि करणत्वम् अबाधितम् इति कृत्वा जातेः करणत्वं स्वीक्रियते इति खण्डदेवाचार्यैः मीमांसा ग्रन्थेषु निरूपितमस्ति। एतैस्तु वैयाकरणेस्तु व्यक्तौ शक्तिः अंगीकृता, परन्तु नैयायिकैः जातिविशिष्टव्यक्तौ शक्तिः स्वीकृता अस्ति। जातिविशिष्टव्यक्तौ शक्तिः स्वीकृता इत्युक्तौ तत्र जात्याकृतिव्यक्तयः पदार्थः इति तत्र प्रयोगः कृतः। पदार्थः इति एकवचनशब्दप्रयोगः कृतः अस्ति। अतः जातौ तथा च आकृतिः नाम सम्बन्धः तथा च व्यक्तिः एतेषु त्रिषु एका शक्तिः अस्ति इति स्वीकृतम्। अतः जातिविशिष्टव्यक्तौ शक्तिः नैयायिकेन स्वीकृतः अस्ति। तथा सति तत्र घटत्वस्य घटस्य च यः समवायः सम्बन्धः वर्तते सः सम्बन्धः भवति वृत्तिभास्यः सम्बन्धः। नाम वृत्तिः तत्र शक्तिवृत्तिः भवति। शक्तिवृत्त्या भासमानः सम्बन्धः तत्र समवायाख्यः सम्बन्धः वृत्तिभास्यः इति उच्यते। आकाङ्क्षाभास्य सम्बन्धः भवति नीलोघटः इत्यादि स्थले आकाङ्क्षाभास्य सम्बन्धः भवति। आकाङ्क्षाभास्य सम्बन्धः इत्यस्मिन् विषये किञ्चित् सामान्यतः प्रसिद्धमेव किञ्चित् निरूपयामि। आकाङ्क्षा मर्यादया इति उच्यते, संसर्गमर्यादया इति उच्यते, आकाङ्क्षाभास्यम् इति उच्यते। एवं रीत्या भिन्नभिन्नरीत्या तस्य व्यवहारः दृश्यते। संसर्गमर्यादया लभ्यते इति उच्यते। तत् कथम् इति किञ्चित् चिन्तनीयम्। घटपदस्य इदानीं घटपदार्थे शक्तिः अस्ति। घटमाने इत्यत्र कर्मत्वे शक्तिः अम्प्रत्ययस्य अस्ति। परन्तु घटपदार्थ अम्पदार्थयोः मध्ये विद्यमानः कश्चन सम्बन्धः, स च सम्बन्धः निष्ठत्वरूपसम्बन्धः। सः सम्बन्धः केन लब्धः इति विचारः यदा क्रियते तत्र शब्देनैव अर्थस्य उपस्थितिः अपेक्षते। शब्देन यदि अर्थस्य उपस्थितिः नास्ति चेत् तर्हि अतिप्रसङ्गः भवति अवश्यम्। उदासीन पटादीन अविबोधः स्यात्। घटमाने इति प्रयुक्ते शब्देन अनुपस्थापितः अपि अर्थः कदाचित् तत्र भायात् इति कृत्वा अवश्यं तत्र किम् अपेक्षते, वृत्तिज्ञानादीन पदजन्यपदार्थोपस्थितिः एव शब्दबोधं प्रति कारणम् इति स्वीकृतम्। तर्हि अयं यः सम्बन्धः अस्ति निष्ठत्वाख्यसम्बन्धः तस्य भानं तु शब्देन न भवति। तर्हि कथं तस्य भानम् इत्युक्तौ संसर्गमर्यादा इति उच्यते। अत्र अस्मद् बाल्ये एकम् उदाहरणम् अस्मद्गुरुभिः अत्र उच्यते। यदा वयम् आपणे गच्छामः, आपणे गत्वा गृहनिर्माणकाले बहूनि तत्र इदं किं स्विच् बोर्ड् स्वीक्रियते। तत्र गृहे योजनार्थं तादृश स्विच् बोर्ड् स्वीक्रियते। यदा स्विच् बोर्ड् स्वीकृत्य तस्मै धनं दीयते तदवसरे सः किं ददाति, तस्य स्क्रू इत्यादिकं ददाति। तत्र अयं यः विक्रेता अस्ति सः पृच्छति अस्य स्विच् बोर्ड् कृते कियत् धनं जातं, स्क्रू कृते कियत् धनं जातम्। तदा आपणिकः वदति स्विच् बोर्ड् कृते एतावत् धनं जातं, किमपि 1000 रूप्यकं जातम्, इदं स्क्रू फ्री अस्ति इति वदति। इदं स्क्रू यदस्ति तत् फ्री अस्ति इति वदति। नाम तत्र तस्य कृते मूल्यं न भवति। అందరూ నా గ్రూప్ వాడు కాదు, అందరూ వేరే వేరే పేర్లు। तस्य यदा संयोजनं कर्तव्यं भवति तत् तेन विना न तस्य उपयोगः कर्तुं न शक्यते।
अतः तस्य यन्त्रस्य यदि उपयोगः अपेक्षते चेत् तत् संयोजकस्यापि अपेक्षा अस्ति। अतः तत् फ्री मध्ये लभ्यते। तथा अयं सम्बन्धः यः अस्ति संसर्गमर्यादया लभ्यः यः सम्बन्धः सः फ्री लभ्यते इति उच्यते। नाम तद् योग्यः तत्र तत्र भासमानः संसर्गमर्यादया लभ्यते। तदर्थं पदस्य अपेक्षा नास्ति। पदाभावेपि वाचकपदाभावेपि अयं सम्बन्धः योग्यः आकाङ्क्षायोग्यः तत्र सम्बन्धः अयं लभ्यते इति। तत्र च सम्बन्धः यः अस्ति आकाङ्क्षाभास्य सम्बन्धः स च सम्बन्धः भेदसम्बन्धः अभेदसम्बन्धः इति विविधः सम्बन्धः भवति। तत्र भेदसम्बन्धः अभेदसम्बन्धः इत्यत्र आदौ भेदसम्बन्धस्य विषये यदि वयं पश्यामः, राज्ञः पुरुषः इति वर्तते। राज्ञः पुरुषः इत्यत्र षष्ठी प्रयोगः अस्ति राज्ञः इति। तत्र षष्ठी प्रयोगः यत्र भवति राजपदार्थस्य राजपदस्य राजार्थः, षष्ठ्याः तत्र स्वत्वमर्थः, स्वत्वञ्च यथेच्छविनियोगयोग्यत्वं। तादृश षष्ठ्यर्थस्वत्वे राजपदार्थस्य निरूपितत्वसम्बन्धेन अन्वयः भवति। राजनिरूपितं स्वत्वं। तर्हि तच्च स्वत्वं कुत्र अस्ति? पुरुषे वर्तते। पुरुषे तत्स्वत्वं केन सम्बन्धेन अस्ति? आश्रयतासम्बन्धेन अथवा स्वरूपसम्बन्धेन पुरुषे अस्ति इति स्वीक्रियते। तत्र तादृश षष्ठ्यर्थ स्वत्वे प्रकृत्यर्थ राज्ञः अर्थात् राजपदार्थस्य निरूपितत्वसम्बन्धेन अन्वयः स्वीक्रियते। स च सम्बन्धः भेदसम्बन्धः भवति। अतः आकाङ्क्षामर्यादया संसर्गमर्यादया क्वचित् तत्र भेदसम्बन्धेनापि तत्र भानं दृष्टमस्ति इति। एवं नीलोघटः इत्यस्मिन् स्थले तावत् अभेदसम्बन्धः भवति। समानविभक्तिकपदार्थयोः अभेदसम्बन्धः इति कश्चन नियमः। तत्र प्रथमान्तमेव अत्र पदद्वयम् अस्ति, नीलः घटः इति। नीलपदस्य तावत् नीलरूपे शक्तिः अस्ति, परन्तु गुणे शुक्लादेः पुंसि गुणलिङ्गास्तु तद्वति इति न्यायेन नीलपदं यदस्ति तत् वस्तुगत्या नीलरूपे शक्तं चेदपि यदा घटपदसमभिव्याहृतं भवति तथा गुणिपदसमभिव्याहृतं यदा भवति, गुणिवाचकपदसमभिव्याहृतं यदा भवति तदा नीलपदं नीलरूपविशिष्टमेव अर्थं बोधयति। नीलरूपविशिष्टमर्थं बोधयति, अर्थात् नीलरूपवती तस्य लक्षणा स्वीक्रियते। शक्तिः नीलरूपस्य नीलपदस्य नीलरूपे एव शक्तिः अस्ति, परन्तु लक्षणया नीलरूपवतः भानं भवति। अतः घटपदार्थस्य नीलपदार्थेन कः सम्बन्धः इत्युक्तौ अभेदसम्बन्धः। तेन च घटपदार्थमुख्यविशेषक तादृश नीलपदार्थस्य अभेदसम्बन्धेन अन्वयः भवति। नीलपदार्थः नीलरूपवत् अतः नीलरूपवदभिन्नः घटः इत्याकारकः शब्दबोधः भवति इति। अतः एतादृश अभेदसम्बन्धेन तत्र भानं दृष्टमस्ति इति। एवञ्च व्युत्पत्तिवादग्रन्थस्य अध्ययनस्य इदमेव मुख्यं फलमस्ति। आरम्भे बाल्ये अस्माकं निधाय हृदि विश्वेशं विधाय गुरुवन्दनं बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः इत्यादि स्थलेषु तत्र तत्पदस्य शब्दबोधः वर्ण्यते, शब्दबोधपरिष्कारः वर्ण्यते। बाल्ये अस्माभिः कण्ठस्थमपि तस्य कृतमस्ति, शब्दबोधानां कण्ठस्थमपि कृतं। यदा कण्ठस्थं कृतं तस्य अर्थः अस्माभिः नावगतः, ते पदार्थाः न दृष्टाश्च, परन्तु व्युत्पत्तिवादस्य तथा सामर्थ्यमस्ति। शब्दानां तथा शब्दबोधानां शब्दबोधस्य आनुपूर्वेः कण्ठस्थीकरणस्य अपेक्षा न भवति। यदा व्युत्पत्तिवादम् अधीते अयं छात्रः विद्वान् कस्य केन सह कः सम्बन्धः इति तेन ज्ञायते। प्रकृत्यर्थमपि जानाति, प्रत्ययार्थमपि जानाति, सम्बन्धः कः योज्यः तत्र योग्यः इत्यपि जानाति। तदनुरोधेन स्वयमेव तत्र योजनाक्रममपि जानाति, स्वयमेव शाब्दबोधमपि रचयति। शाब्दबोधं रचयन् तत्र परिष्कारः स्वयमेव तत्र निष्पद्यते। अतः अस्मत् गुरुचरणानां परम्परायाम् अस्मत्परम्परायां च बाल्ये शाब्दबोधस्य कण्ठस्थीकरणस्य अभ्यासः नास्ति, नाम सा परम्परा नास्ति। यतोहि एतादृश ग्रन्थ अध्ययनेन स्वयमेव तत्र शाब्दबोधः एतैः कर्तुं शक्यते इत्याशयेन।
अतः यथा यथा योग्यं तत्र तत्र सः सः तत्र अर्थः लभ्यते। व्युत्पत्तिवादे प्रथमाकारकं यद्वर्तते प्रथमाकारकं तथा च द्वितीयकारकं बहु विस्तृततया अत्र प्रतिपादितमस्ति भट्टाचार्यैः। प्रथमाकारके एतादृश अभेदसम्बन्धः कथं भासते, कुत्र भासते, कयोः अभेदसम्बन्धः इत्यादि विचारः, समानविभक्तिकत्वं, तत्र विरुद्धविभक्तिकत्वेपि अभेदसम्बन्धः कथं भवन्ति, वेदाः प्रमाणं तथा च प्रत्यक्षानुमान उपमान शब्दाः प्रमाणानि इति सूत्रकारेण प्रयुक्तम्, एते विचाराः अत्र कृताः सन्ति। अत्र बहु समीचीनः एकः विचारः इत्युक्तौ प्रथमाकारके राजपुरुषवादः, एकः घट्टभूतः विचारः अस्ति, राजपुरुषवादः अस्ति। तादृश राजपुरुषवादे राजपुरुष इत्यत्र कथं समासः, समासार्थकः, विग्रहवाक्यात् कीदृशवाक्यार्थः वर्णनीयः, समासवाक्यात् कीदृशवाक्यार्थः वर्णनीयः, तत्र स्वत्वं यदस्ति तत् तस्य सम्बन्धविधया एव भानं स्वीक्रियतां, कथं कुतः तस्य प्रकारविधया भानं, सम्बन्धविधया भानं वा प्रकारविधया भानं वा इत्यादि विचारं कृत्वा, तथा च शाब्दबोधं प्रति, नाम शाब्दबोधः नाम कः पदार्थः, सामान्यतः उपस्थितौ यः पदार्थः न भातः तादृशपदार्थः इदानीं शब्दबोधे भासते। नाम नैयायिकप्रक्रियायां कथमस्ति, 6 सोपानानि वर्तन्ते। कथं तत्र सोपानानि इत्युक्तौ, बाल्ये तावदनेन घटमानय घटं नय इति आवापोद्वापाभ्यां तेन पुनः पुनः घटशब्दश्रवणमपि कृतं। तथा च तादृशव्यवहारेण तत्र घटपदस्य घटपदार्थे शक्तिः इति तेन अवगतमस्ति। अतः शक्तेः अनुभवः अस्ति, अनुभवः जातः, अनुभवानन्तरं संस्कारः वर्तते आत्मनि न्यायमते। तादृशसंस्कारस्य संस्कारः वर्तते, स्मरणं जायते। तत्र कदा स्मरणं जायते इत्युक्तौ उद्बोधकसद्भावे एव स्मरणं जायते। उद्बोधकं किम् इत्युक्तौ, यदा सः ज्येष्ठो भवति तदा घटमानय इति यदा पदं प्रयुक्तम्, अथवा अयं घटः इति यदा पदं प्रयुक्तं, तादृश घटपदप्रयोगे कृते तत्र किं भवति, पदश्रवणमेव, तस्य पदश्रवणं नाम पदज्ञानं, श्रवणेन्द्रियजन्य पदज्ञानमेव तत्र पदप्रत्यक्षमेव तत्र तस्य उद्बोधकं भवति। तादृश उद्बोधकवशात् बाल्ये तस्य घटपदस्य घटपदार्थे शक्तिः इति शक्तेः यः संस्कारः वर्तते, सः संस्कारः उद्बोधकेन उद्बुद्धः भवति। उद्बुद्धः यः संस्कारः सः स्मृतिं जनयति इति कृत्वा शक्तेः तत्र स्मरणं जायते। अतः शक्तेः अनुभवः, शक्तेः संस्कारः द्वितीयं, तृतीयं तावत् उद्बोधकं, पदज्ञानमिति उद्बोधकं, चतुर्थसोपाने शक्तेः स्मरणं जायते। शक्तिः नाम पद पदार्थयोः सम्बन्धः अस्ति। यथा वह्निधूमयोर्मध्ये व्याप्तिरूपसम्बन्धः वर्तते, तथा पदपदार्थयोर्मध्ये विद्यमानः सम्बन्धः एव शक्तिः, ईश्वरेच्छारूपा अस्ति। सा शक्तिः नाम अन्या न कापि। अतः तादृशसम्बन्धज्ञाने जाते, एकसम्बन्धिज्ञाने जाते अपरसम्बन्धिं स्मारयति इति न्यायेन तत्र अपरपदार्थस्य अपरस्यापि स्मरणं भवति, घटपदार्थस्य स्मरणं भवति। घटपदस्य श्रवणमस्ति, अतः एकसम्बन्धिज्ञानमस्ति, तथा च तयोः सम्बन्धभूतशक्तेः ज्ञानमस्ति, तथा च पदार्थस्य तत्र स्मरणं जायते इति स्वीक्रियते। अतः तादृशपदार्थस्मरणमेव पदार्थोपस्थितिः। यद्यपि उपस्थितिपदं ज्ञानवाचकं, तथापि उपस्थितिपदं स्मरणे एव अत्र उपयुज्यते। अतः पदार्थस्य उपस्थितिः जायते इति पञ्चम षष्ठ सोपाने अस्ति शाब्दबोधः इति। अतः घटम् इति यदा प्रयुङ्क्ते, घटपदार्थस्य उपस्थितिः पञ्चमे क्षणे अस्ति, घटपदश्रवणात्। अम्पदश्रवणाच्च कर्मत्वस्य उपस्थितिः अस्ति। तर्हि शाब्दबोधे नूतनं किं भासते इत्युक्तौ तयोः सम्बन्धः एव अत्र अपूर्वः भवति। अतः अपूर्वस्य भानमेव तत्र शाब्दबोधः इत्युच्यते। तस्मादेव अन्वयबोधः इति तस्य व्यवहारः क्रियते। अन्वयस्य बोधः नाम अन्वयस्य बोधः पूर्वं नासीत्, नाम उपस्थितिवेलायां पञ्चमक्षणपर्यन्तम् अन्वयस्य बोधः नासीत्। अतः पञ्चमे क्षणे तत्र किं भवति, षष्ठे क्षणे किं भवति, अन्वयबोधः भवति, सैव शाब्दबोधः इति उच्यते। अतः शब्देन यत्र अन्वयबोधः भवति सः भवति शाब्दबोधः, अन्वयबोधः इति। एवं रीत्या तत्र राजपुरुषवादे स्वत्वं यद्वर्तते तादृशस्वत्वस्य संसर्गविद्याभानं स्वीक्रियते चेत् लाघवमस्ति इत्यादि विचारं कृत्वा
राजपुरुषयोः अभेदेन अन्वयः भवतु इत्यादि विचारः कृतः। तत्र एका समीचीना युक्तिः उक्ता अस्ति। तात्पर्यज्ञानं यद्वर्तते तात्पर्यज्ञाने तावत् सम्बन्धस्य प्रकारविधया एव भानं भवति। अतः तात्पर्यज्ञानं कारणमिति यैः स्वीक्रियते तद्दशायां तु तादृशस्वत्वज्ञानं स्वत्वं तु प्रकारविधया भासते इति कृत्वा तस्य उपस्थितिः अवश्यम् अङ्गीकर्तव्या। पूर्वपक्षिणां कः आशयः? स्वत्वं संसर्गविधया भासते, नैयायिकमते तावत् विशिष्टबुद्धिं प्रति विशेषणज्ञानं कारणमिति नियमः अस्ति। अतः विशेषणविशेष्ययोः यः सम्बन्धः अस्ति, विशेषणप्रतियोगिकविशेष्यानुयोगिकः यः सम्बन्धः अस्ति, तादृशसम्बन्धज्ञानं तु पूर्वं नापेक्षते। अतः स्वत्वज्ञानं पूर्वं नास्ति चेदपि क्लेशः नास्ति इति पूर्वपक्षिणा आक्षिप्ते इयं समीचीना एका युक्तिः भट्टाचार्यैः अत्र प्रदर्शिता। तात्पर्यज्ञानवेलायां तु भवद्भिः अवश्यं स्वत्वज्ञानस्य कारणत्वम् अवश्यं स्वीकर्तव्यम् इत्यादि रीत्या। एवञ्च राजपुरुषवादः दधिपश्य इत्यादौ दधिपदोत्तरं विभक्तेः लोपः कृतः, तत्र का गतिः? तदुत्तरञ्च आख्यातार्थेन संख्या बुध्यते, आख्यातार्थेन संख्या बुध्यते, तादृशसंख्यायाः कुत्र अन्वयः? प्रथमा विभक्त्या संख्या बुध्यते वा? चैत्रः ग्रामं गच्छति इत्यत्र चैत्रपदोत्तर प्रथमा विभक्त्या संख्या बुध्यते वा, उत गच्छति इत्यत्र आख्यातेन संख्या बुध्यते वा? द्वेधाभानं तु नापेक्षते, गौरवाय स्यात्। अतः केन संख्याबोधः इति विचारः कृतः। आख्यातस्य संख्याबोधकत्वं कथमिति तत्र सुष्ठु निरूपितमस्ति। द्वितीयाकारके तावत् द्वितीयायाः कुत्र शक्तिः? धात्वर्थतावच्छेदकफलशालित्वं कर्मत्वं, धात्वर्थतावच्छेदकफलशालित्वं कर्मत्वम् इति निरूप्य तत्र अन्येषां मतखण्डनमपि कृतं। कैश्चित् तत्र किं कृतम् इत्युक्तौ द्वितीयायाः व्यापारे शक्तिः अङ्गीकृता। व्यापारे शक्तिः यदि अङ्गीक्रियते चेत् तर्हि चैत्रः ग्रामं गच्छति इत्यस्मिन् स्थले शाब्दबोधः कीदृशः भवति? चैत्रमुख्यविशेष्यक, चैत्रपदार्थमुख्यविशेष्यक, गच्छति इत्यत्र गमधातोः उत्तरदेशसंयोगानुकूलव्यापारः अर्थः, आख्यातस्य कृतिः अर्थः। एवञ्च उत्तरदेशसंयोगानुकूलकृतिमान्, चैत्रः उत्तरदेशसंयोगानुकूलकृतिमान् इति तत्र शब्दबोधः वस्तुगत्या भवति। परन्तु यत्र द्वितीया प्रयोगः भवति तादृशस्थले चैत्रः ग्रामं गच्छति इति तत्र तावत् व्यापारः इदानीम् अर्थः इति स्वीक्रियते चेत् त्यजिगम्योः पर्यायतापत्तिः इत्यादि विचारः कृतः। तथा च धात्वर्थतावच्छेदकफलशालित्वम् इत्येव उच्यते चेत् न पर्याप्तं, यत् प्रसिद्धं परसमवेतत्वादिकमपि अवश्यं निवेश्यम्, अन्यथा मल्लो मल्लं गच्छति इत्यादि स्थले द्वितीया अनुपपत्तिः इत्यादि विचारः तत्र द्वितीयाकारके कृतः अस्ति। तदुत्तरं तृतीया इत्यारभ्य सप्तमीकारकपर्यन्तं व्युत्पत्तिवादे प्रति सर्वाः विभक्तयः निरूपिताः, विभक्तीनाम् अर्थः अत्र निरूपितः अस्ति। प्रायः भट्टाचार्यैः एकः स्वकीयः सिद्धान्तः इति तथा प्रकटनं न कृतं। यः योग्यः तत्र भवति, यश्च लघुभूतः अस्ति तादृशलघुभूतमेव तत्र अर्थं तत्र भट्टाचार्यः वदति। क्वचित् तत्र लक्षणापि वक्तव्या भवति। यथा इदानीं घटं जानाति इत्यस्मिन् स्थले घटपदोत्तरद्वितीयायाः कर्मत्वम् अर्थः इति उच्यते चेत् कीदृशं तत्र कर्मत्वम् इत्युक्तौ विषयत्वरूपं कर्मत्वं वक्तव्यं भवति। अतः ज्ञानविषयत्वं, ज्ञातो घटः, इदं घटं जानाति इत्यत्र तत्र किं वक्तव्यं भवति? ज्ञानविषयत्वम् विषयत्वरूपमेव अत्र कर्मत्वं वक्तव्यं भवति घटपदोत्तरद्वितीयाविभक्तेः इति रीत्या तत्र विभक्तेः लक्षणापि अत्र निरूपिता अस्ति। चतुर्थी कारके पंचम्यां तथा च षष्ठीकारके निर्धारणषष्ठीस्थले अपि समीचीन विषयः अत्र भट्टाचार्यस्य वर्तते। सप्तमीकारकं स्त्रीप्रत्ययप्रकरणं, तदुत्तरं तद्धितप्रकरणं, तद्धितप्रकरणे पौषीरात्रि इत्यादीनां कथं प्रयोगः, अत्र ज्योतिष्यज्ञानं सम्यक् अपेक्षते, तेन अत्र पौषीमासः, पौषीरात्रिः इत्यादि व्यवहारः, पौषीसंवत्सरः इत्यादि व्यवहारः कथं भवति इति सम्यक् निरूपितम्। तदुत्तरञ्च विस्तृततया लकारार्थविचारः, दशानामपि लकाराणां तत्र विचारः कृतः अस्ति। तत्प्रसङ्गतया लङ् लकारे प्राभाकरमतखण्डनमपि भट्टाचार्यैः कृतम्। तैः यः अर्थः उच्यते तत् खण्डयित्वा भट्टाचार्यैः स्वकीयः तत्र अर्थः प्रकाशितः अस्ति। एवं रीत्या लकारार्थविचारे बहु विस्तृतविचारः कृतः। तत्र इदानीन्तनैः पेरीशास्त्रिभिः
बहु सुन्दरव्याख्यानं सुलभव्याख्यानं तैः रचितं तत्र वर्तते। एवं रीत्या व्युत्पत्तिवादस्य ग्रन्थशरीरं वर्तते। बहु विस्तृतः अयं ग्रन्थः। अस्य ग्रन्थस्य निरूपणम् एकघण्टाभ्यन्तरे बहु दुस्साध्यम्। तथापि केवलं तत्र विषयानुक्रमणिकावदेव अस्माभिः अत्र इदानीं विचारः अत्र कृतः अस्ति। तादृश व्युत्पत्तिवादग्रन्थः। परन्तु मया अवलोकितग्रन्थेषु यत्र कुत्र लाघवम् इति यदि वयम् आलोचयामश्चेत् सर्वतः श्रमम् अनुभूय खण्डदेवाचार्यैः किं कृतम् इत्युक्तौ सर्वत्र कर्मत्वं नाम किम् इत्युक्तौ अखण्डोपाधिः इति उक्तम्। अखण्डोपाधिः कर्मत्वं, करणत्वम् अखण्डोपाधिः, सम्प्रदानत्वम् इत्यादिकं सर्वमपि अखण्डोपाधिः इत्येव तैः उपपादितम्। नाम तथा किमपि निर्वक्तुं न शक्यते। तादृश विजातीय अखण्डोपाधिः इत्येव खण्डदेवाचार्यैः निरूपितम्। अपरोपि एकः विषयः समीचीनः भट्टाचार्यैः निरूपितः द्रष्टव्यः चेत् वस्तुगत्या शब्दतन्त्रम् इति कस्य गृहमित्युक्तौ वैयाकरणानां तेषामेव तत्र स्वातन्त्र्यमस्ति। अस्य शब्दस्य अत्र शक्तिः, अस्य शब्दस्य अत्र शक्तिः इति निर्णायकत्वं वैयाकरणानामेव अस्ति। यतोहि साधुरेव प्रयुञ्जीत, एते एव साधवः इत्यादि तत्र पदानां साधुत्वनिर्णायकं निर्णायकत्वसामर्थ्यं तेषामेव अस्ति। तथापि हेतौ इति यत् सूत्रमस्ति, पाणिनिसूत्रं हेतौ इति यत् सूत्रमस्ति, तद्विवरणावसरे वैयाकरणानां तत्र किञ्चित् तत्र गौरवं प्रतिभाति। उदाहरणार्थम् इदं तृतीयाकारके निरूपितं भट्टाचार्यैः व्युत्पत्तिवादे हेतौ इति सूत्रं। तत्र विकल्पेन धूमेन वह्निमान् इति प्रयोगः द्रष्टव्यः। धूमेन वह्निमान् इति प्रयोगे विकल्पेन तत्र तृतीया अपि भवितुमर्हति, पञ्चमी अपि भवितुमर्हति इति वर्तते। तत्र धूमेन इत्यत्र धूमशब्दस्य कः अर्थः, वह्निशब्दस्य कः अर्थः इत्यत्र तृतीयायाः अर्थात् पञ्चम्याः क्षम्यतां, धूमेन इत्यत्र तृतीयायाः कः अर्थः इत्युक्तौ कारणं वस्तुगत्या कारणत्वम् इति अर्थः। तथापि कारणत्वं यदस्ति इदं तत् उभयसाधारणमस्ति। प्रयोजकत्व कारणत्व उभयसाधारणं भवति। अतः वह्निज्ञानजनकत्वं कस्य वर्तते इत्युक्तौ धूमज्ञानस्य वर्तते। यद्यपि साक्षात् वह्निज्ञानजनकत्वं धूमज्ञानस्य अस्ति। अतः धूमज्ञानस्य वह्निज्ञानजनकत्वम् अस्ति चेदपि तादृश वह्निज्ञानजनक धूमज्ञान विषयत्वं कुत्र अस्ति, धूमे अस्ति। अतः कारण तावच्छेदक मुक्षिप्रविष्टः भवति धूमः। अतः प्रयोजकत्वम् इति अर्थं स्वीकृत्य ज्ञानज्ञाप्यत्वे एव तत्र निरूढलक्षणम् उपपादिता भट्टाचार्य गदाधरभट्टाचार्य। परन्तु वैयाकरणैः किं कृतम् इत्युक्तौ तत्र धूमपदस्य धूमज्ञाने लक्षणा स्वीकृता, वह्निपदस्य वह्निज्ञाने लक्षणा स्वीकृता। हेतोविति सूत्रं यस्मात् श्रूयते तस्मात् तत्र पञ्चम्याः जनकत्वम् इत्येव तत्र अर्थः, जनकत्वे शक्तिः अस्ति इति। परन्तु जनकत्वे शक्तिः तैः उपपादिता, परन्तु तावतापि धूमपदस्य वह्निपदस्य उभयोः अपि अत्र इदानीं ज्ञाने लक्षणा स्वीकर्तव्या इति पदद्वय लक्षणापत्तिः तेषां मध्ये अस्ति। परन्तु भट्टाचार्यैः गदाधरभट्टाचार्यैः अनुशासनानुरोधेनैव पाणिनिसूत्रानुरोधेनैव हेतोविति शब्दस्य प्रयोजकत्वेपि तत्र व्यवहारः अस्ति, हेतुशब्दस्य प्रयोजकत्वेपि व्यवहारः अस्ति इति कृत्वा तादृश प्रयोजकत्वं नाम ज्ञानज्ञाप्यत्वम् इति अर्थं स्वीकृत्य वह्निपदस्य वह्निरेव अर्थः, धूमपदस्य धूमः एव अर्थः। तादृश धूमस्य क्षम्यतां धूमज्ञानज्ञाप्यत्वं वह्नौ अस्ति, धूमज्ञानजन्य ज्ञानविषयत्वं वह्नौ अस्ति इति तत्र ज्ञानज्ञाप्यत्वम् इति अर्थः तत्र भट्टाचार्यैः वर्णितः अस्ति। अतः एतादृशलाघवम् अङ्गीकृत्य वैयाकरणानाम् अपेक्षया, अतः मया आदौ एव प्रतिज्ञातं यत्र अनुकूलमस्ति तत्र वैयाकरणानां मतमेव स्वीक्रियते, सैव अर्थः स्वीक्रियते। यत्र च एतादृश गौरवमस्ति तत्र निस्सङ्कोचतया भट्टाचार्यः अनुशासनसिद्धमपि अर्थात् तत् परम्परासिद्धमपि अर्थं खण्डयित्वा स्वस्य कञ्चन विशेषं तत्र उपस्थापयति भट्टाचार्यः।
अतः व्युत्पत्तिवादग्रन्थः अवश्यम् अस्माभिः अध्येयः। तस्य लाभः अयमस्ति, वेदान्तग्रन्थे अस्माकं द्वैतवेदान्ते तावत् शब्दार्थनिर्णयार्थम् इति कश्चन ग्रन्थः न प्रवृत्तः अस्ति। नाम कस्य प्रत्ययस्य कुत्र शक्तिः तत्तत् प्रसङ्गानुसारेण व्यासतीर्थश्रीमच्चरणैः आख्यातार्थनिरूपणादिकं कृतं तर्कताण्डवे, तथा च तत्तत् ग्रन्थेष्वपि तत्र तत्र प्रत्ययस्य कः कः अर्थः इति निरूपितमस्ति, परन्तु तदर्थमिति विशिष्टः ग्रन्थः नास्ति। कुतः यथा व्यवहारे भट्टनयः इति तैः अद्वैतसिद्धान्ते यथा स्वीक्रियते तथा व्यवहारे न्यायनयः इत्युक्तौ यद् अबाधितं तादृशं नैयायिकमतमपि अस्माभिः स्वीक्रियते इति कृत्वा एतादृशव्युत्पत्तिवादाध्ययनस्य लाभः कः इत्युक्तौ एतादृशप्रत्ययानाम् अर्थज्ञानं तथा च कः सम्बन्धः तत्र योज्यः इति सम्बन्धज्ञानं च भवति। कीदृशः शब्दबोधः वर्णनीयः इति अस्माभिः शब्दबोधचिन्ता अवश्यं कर्तुं शक्यते। अतः प्रमाणनिर्धारणार्थं प्रवृत्ताः नैयायिकाः, वेदान्तिनः न प्रमाणनिर्धारणार्थं प्रवृत्ताः, स्वयं शिवदाचार्यैः एव नवलक्षणत्वादिकरणे उक्तं च इदम्। अतः प्रमाणनिर्धारणार्थं प्रवृत्ताः ये नैयायिकाः तैः ये विषयाः साधिताः अबाधिताश्च तान् विषयान् अस्माभिः सम्यक् आलोढ्य सम्यक् ज्ञात्वा अस्माभिः वेदान्ते तस्य उपयोगः अवश्यं कर्तुं शक्यते इति अस्य ग्रन्थस्य महान् एकः लाभः उपकारश्च वर्तते। अस्य नियमाः इत्युक्तौ प्रत्ययानां प्रकृत्यर्थान्वितस्वार्थबोधकत्वम् इत्यादि नियमाः, तथा च एकदेशान्वयः न अङ्गीक्रियते, तदर्थं महान् प्रयासः क्रियते भट्टाचार्यैः। प्रथमकारके एकदेशान्वयः यथा न भवेत् तथा यत्नः क्रियते। यत्र तावत् सापेक्षं भवति गुरुकुलम् इत्यादि स्थले गुरोः कुलं गुरुकुलम् इत्यादि तादृश सापेक्षस्थले तावत् एकदेशान्वयः अङ्गीकृतः, परन्तु यावत् सम्भवं तावत् तु एकदेशान्वयः अवश्यं तत्र न स्वीकृतः। यथा सामर्थ्यभङ्गः भवेत् तथा सामर्थ्यभङ्गः यथा न भवेत् तथा परिरक्षितमस्ति भट्टाचार्यैः। अतः तादृशनियमाः अत्र मध्ये मध्ये नियमाः इत्युक्तौ कार्यकारणभावाः एव, न अन्यत्। विलक्षणकार्यकारणभावं प्रकल्प्य तत्र तेन निर्वाहः क्रियते इति। एवं रीत्या व्युत्पत्तिवादस्य अध्ययनम् अवश्यं विधेयं। व्युत्पत्तिवाद अध्ययनं कथमस्ति इत्युक्तौ अस्य ग्रहणं सामान्यतः व्युत्पन्नस्यापि अस्य ग्रहणं सुलभमस्ति। व्युत्पत्तिवादग्रहणे महान् श्रमः नास्ति। किञ्चित् यः शास्त्रान्तरज्ञानवान् अस्ति, किञ्चित् व्युत्पन्नः यः अस्ति, सः अवश्यं व्युत्पत्तिवादं ग्रहीतुं प्रभवति, परन्तु अस्य धारणं बहु क्लिष्टमस्ति अस्य धारणम्। अस्य बहु विस्तृतः अयं ग्रन्थः, मूलपुस्तके प्रायः 200 पत्रात्मकः अयं ग्रन्थः। अतः धारणे क्लेशः कुतः इत्युक्तौ तत्र अनेकानि मतानि निरूपितानि सन्ति। अतः नाम सामान्यतः यदा लिङ्क् भवति, नाम एतदुत्तरम् एतमयं विषयः अयं विषयः इति यदा भवति तदा झटिति अस्माकं धारणं सम्भवति, परन्तु अत्र अनेकानि मतानि निरूपितानि, अनेकानि सूत्राणि अत्र निरूपितानि, तत्र स्वकीय अभिप्रायः कः, स्वकीय परिष्कारः कः, तथा च अनेकानि उदाहरणानि निरूपितानि। अतः अवश्यं बहुधा अभ्यासेनैव बहु आवृत्य एव अयं ग्रन्थः सम्यक् बुद्धौ धर्तुं शक्यते। अतः महान् आयासः अस्य पृष्ठे अपेक्षते। तादृशः अयं व्युत्पत्तिवादग्रन्थः। तर्कशास्त्रचूडामणिः यः गदाधरः, सर्वे अपि विद्वांसः यस्य शैलीमेव अनुसरन्ति, तादृशभट्टाचार्यस्य ग्रन्थस्य उपरि एव अनेकानि प्रौढपत्राणि दृश्यन्ते। केवल सामान्यनिरुक्तेः एव 80 प्रौढपत्राणि सन्ति इति श्रूयते। कालीशाङ्करी, बलदेवी, गोलोक इत्यादि तत्र प्रसिद्ध प्रौढपत्राणि। तादृशग्रन्थकृता भट्टाचार्यैः कीदृशः अपि ग्रन्थः अस्माभिः विश्वसितुमेव न शक्यते। येन प्रामाण्यवादः रचितः, येन सामान्यनिरुक्तिसदृशः रचितः, येन चतुर्दशलक्षणी सदृशः ग्रन्थः रचितः, तादृशभट्टाचार्येण एतादृश व्युत्पत्तिवादः ग्रन्थः रचितः। सरलः अपि अस्ति, तथैव
बहु क्लिष्टः अपि अस्ति। तादृशग्रन्थः रचितः भट्टाचार्यैः इति। तादृश व्युत्पत्तिवादस्य यथासम्भवं यथा कालं किञ्चित् तत्र निरूपणं कृतमस्ति। एतादृश अवकाशं प्रदत्तवद्भ्यः आचार्यवर्येभ्यः राघवेन्द्राचार्य पूज्य आचार्य राघवेन्द्राचार्येभ्यः तेषां चरणयोः नमस्कारान् समर्पयामि। तथा च तेषां विद्यार्थिभिः मम सम्पर्कः कृतः। तेषामपि अहं कार्तज्ञं व्याहरामि। अत्र यदि केचन दोषाः स्युः ते दोषाः अवश्यं परिहर्तव्याः, क्षन्तव्याश्च। कश्चन गुणांशः अस्ति चेदेव सः गुणांशः भवद्भिः स्वीकर्तव्यः इति अहं प्रार्थयित्वा विरमामि। श्रीकृष्णार्पणमस्तु। धन्यवादः आचार्य। एतावत् कालपर्यन्तम् आचार्यवर्याः व्युत्पत्तिवादे मुख्यांशाः के सन्ति इति विहगावलोकनन्यायेन अत्यन्तं समीचीनतया प्रत्यपादि। इदानीम् आचार्याः राघवेन्द्राचार्याः अस्य कार्यक्रमस्य विषये ईषदिव व्याहर्तुम् इच्छन्ति। श्रीगुरुभ्यो नमः। हरिः ओम्। पादमूलपर्यन्तं गुरूणाम् कृतिं स्मरेत्, तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः। श्रीगुरुभ्यो नमः। हरिः ओम्। अद्यतनदिवसे अस्माकं प्रियमित्रं तर्करत्नं विजयविठ्ठलाचार्य संधल महोदयाः ये खलु होळे नरसीपुरक्षेत्रे सत्यधर्मविद्यापीठस्य मुख्य अध्यापकाः प्रांशुपालपदवीधराः विराजन्ते तमाम्। तेषां विशिष्टया व्याख्यया सभामिमां सम्भूषयाञ्चक्रुः। तेषां पाण्डित्यपरिणतिविषये वक्तुम् अहं न समर्थः। तत्र ते एव प्रमाणभूताः सन्ति। अस्मिन् गणे ये प्रविष्टाः छात्राः उभयविध छात्राः सन्ति। तत्र किञ्चित् शबल स्तोत्रगणः वर्तते। लौकिकाः जिज्ञासवः अत्र सम्मिलिताः सन्ति। ये खलु द्वैत वेदान्तशास्त्रे प्रकरणाध्ययने इदानीं साम्प्रतं प्रवृत्ताः। तत्र अस्मत् गुरुकुलछात्राः विद्वित्सवः न्याय व्याकरणादिशास्त्रग्रन्थ आसक्ताः तेपि अत्र सम्मिलिताः सन्ति। अतः कार्यक्रमोऽयम् अनेन उद्देश्येनैव प्रवृत्तः मया चिन्तितः यद् विद्यार्थिभिः एतादृशाः विशिष्टाः व्याख्याः विशिष्टैः विद्वद्भिः तावत् श्रोतव्याः, येन कारणेन तेषाम् आसक्तिः वर्धते, पुरो विद्यमानग्रन्थानां च परिचयः लभ्यते। यथा आचार्यैरुक्तं सम्यक् अद्यैव मया एतस्य विषये प्रस्तुतिः कृता छात्राणां सविधे यत् आदौ वयं बाल्ये वयस्येव शाब्दबोधम् अधीमहि, किन्तु तदा किं कस्य किमर्थम् इति तु तत्र चिन्ता न प्रवर्तते, केवलं तस्य रटनं भवति। तस्य महान् उपयोगः न वर्तते। तदा एव स्मरणं, तदा एव विस्मरणन्ति जायते, तस्य प्रयोजनं किमपि नानुभूयते। परं प्राचीना न्यायशास्त्राध्ययनशैली पद्धति आचार्यैः उदाहृता वर्तते, यत्र कालक्रमेण मम तु एवं चिन्ता वर्तते, यथा वयं मातृभाषाम् अधीमहे तत्र न क्लेशः अनुभूयते, अधीतस्य विस्मरणं न जायते, तस्य प्रयोगेण इतोपि तस्य संवर्धनमेव क्रियते। तद्वत् अत्रापि शाब्दबोधक्रमः तेन सम्यक् भवितुम् अर्हति इति आचार्यैः सुष्ठु प्रतिपादितं। प्रायः एकसंवत्सरात्मकम् अध्ययनं कृत्वापि एकस्मिन्
तावत् घण्टा समये अस्माभिः यावत् आचार्य उपन्यासेन अवगतं संवत्सरमधीत्यापि तत् अवगन्तुं दुश्शकमस्ति। अतः एतादृश अमूल्य तेषां समयदानेन सभामिमां भूषितवते विजयविठ्ठलाचार्याय नितान्तम् अहं कार्तज्ञपुरस्सरं नमस्कारान् च समर्पयामि। एवमेव काले काले च तेषाम् आगमनेन सभामिमां सम्भूषयन्तु इति मत्पक्षतः, विद्यार्थिपक्षतः, आत्माश्रमपक्षतः च अहं पुनः प्रार्थयित्वा मम वाग्व्यापारात् विरमामि। धन्यवादः आचार्य। धन्यवादाः आचार्य। इयं हृदयविद्याविलासे प्रथमः विलासः इति नामधरी सभा अत्रैव समाप्तिमेष्यति। अग्रे अपि एवमेव विलासाः अस्यां सभायां सम्भवन्ति। तत्र उपस्थिताः भूत्वा सर्वे विद्यामिमाम् अग्रे सारयन्तु इति प्रार्थयन् विरमामि। नमस्कारः। श्रीकृष्ण। नमस्कारः, धन्यवादः। हरे